व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य तत्रापि अन्तादिवच् इति सूत्रस्य विचारः प्रचलति। अन्तादिवच् इति सूत्रं यद्वर्तते तत् अतिदेशसूत्रमस्ति। अत्र पूर्वम् एतस्य सूत्रस्य प्रयोजनविषये पूर्वं भगवता भाष्यकारे चिन्तितं। प्रयोजनस्य अनन्तरम् अत्र विचारः सञ्जातः यत् एतस्य सूत्रस्य कार्यद्वयं यद्भवति अनेन सूत्रेण आद्यन्तवद्भावः परादिवद्भावः। तत्र आदिवद्भावस्य अन्तवद्भावस्य प्रयोजनमपि ज्ञातं स्यात्। एतदर्थं कश्चन प्रयत्नः विधेयः। तत्र पूर्व कस्य विवेचनं भवतु, आद्यन्तवत् तत्र परादिवद्भावस्य आद्यन्तवद्भावस्य वा। तत्र क्रमः वर्तते आद्यन्तभावस्य। तेन पूर्वम् आद्यन्तभावविषये भगवता भाष्यकारेण विचारः कृतः। अथाद्यन्तवत्ते कानि प्रयोजनानि इति वाक्ये तत्र आद्यन्तवद्भावस्य अनेकानि प्रयोजनानि भगवता भाष्यकारेण अत्र उपात्तानि, येषां समीक्षणमपि भगवता भाष्यकारेण विहितं। तत्र यानि यानि मुख्यानि प्रयोजनानि तानि भगवता भाष्यकारेण अङ्गीकृतानि। एतस्य विवेचनस्य अनन्तरम् अत्र विवेचनं भवति आदिवद्भावस्य कानि प्रयोजनानि। अत्र आदिवद्भावस्य इत्युक्ते परादिवद्भावस्य, आद्यन्तभावस्य इत्युक्ते पूर्वान्तवद्भावस्य। पूर्वान्तभावस्य यानि प्रयोजनानि तानि कथितानि। परादिवद्भावस्य यानि प्रयोजनानि तानि उच्यन्ते। तत्र पूर्वं परादिभावस्य प्रयोजनं प्रगृह्यसंज्ञा विषये उक्तं। यस्य विषये सम्पूर्णमपि विवेचनं पूर्वदिने कृतम् आसीत्। अनन्तरम् आङ्ग्रहणे पदविधौ प्रयोजनं वार्तिककारेण उक्तं। यत्र अद्याहते कदाहते इति आङ्ग्रहणस्य प्रयोजनविषये उदाहरणानि तत्र दत्तानि। तद्विषयेपि चिन्तनं जातम्। अद्य यद्विवेचनं भवति तदस्ति आटश्च वृद्धिविधौ। आटस्य वृद्धि विधौ आदिवद्भावस्य
अर्थात परादिवद्भावस्य प्रयोजनं वर्तते। कथं प्रयोजनं भवति, कुत्र एवं भूतम् उदाहरणं वर्तते यत्र तादृशं प्रयोजनम् अंगीक्रियते। एतद्विषये भाष्यकारेण उदाहरणद्वय प्रसक्तम्। अद्यैहिष्ट कदैहिष्ट कदैहिष्ट। अत्र यत् प्रयोजनमत्र दत्तं तत्र ईह वितर्के इति धातु, ईहते ईहेते ईहन्ते। अस्मात् धातोः यदा अत्र लुङ् लकारः भवति तदा आड् जादीनाम् इति सूत्रेण अत्र आडागमः भवति लुङ् परे। आटस्य वृद्धौ सत्याम्, आटेच परे वृद्धिरेकादेशस्य इति तस्य अर्थः। तस्मिन् परे ऐह ल इति भवति। ल इत्यस्य स्थाने अत्र ता प्रत्ययः तस्य सार्धातुक संज्ञायां जातायां प्राप्तं शपं प्रबाध्य अत्र चिली लुङ् इति सूत्रेण चिली प्रत्ययः तस्य स्थाने सिच आदेशः। सिचः अर्धातुकत्वात् अर्धातुकश्चेट् बलादेः इति सूत्रेण ईडागमे ऐह ई सा त इत्यवस्थायां सकारस्य आदेश प्रत्यययोः इति सूत्रेण शत्रे तकारस्य ष्टुत्ते ऐहिष्ट इति रूपं भवति। अद्य ऐहिष्ट इत्यवस्थायां वृद्धिरेच इति सूत्रेण वृद्धौ सत्याम् अद्यैहिष्ट इति प्रयोगः भवति। एवं कदा ऐहिष्ट इत्यत्रापि सन्धौ सत्यां कदैहिष्ट इति प्रयोगः भवति। अत्र किमस्ति, यदा अत्र आठत्वम् आनेयं भवति एकादेशे आठतो धर्मः, तदा अत्र परादिवद्भावः भवति। अत्र परः ऐ इत्यत्र आट् वर्तते। तत्र तन्निष्ठा यः आठतो धर्मः परः ऐ हिष्ट। अत्र परः किं वर्तते, ऐहिष्ट वर्तते। तस्य आदिवर्णः ऐ इति यत्र आठतो धर्मः वर्तते स धर्मः परादिवद्भावेन अद्यैहिष्ट अत्र ऐकारे आदेशे आनेयं भवति। एवमेव अद्यैहिष्टत्रापि कदैहिष्ट्यते। आटः आद्य शब्दस्य अत्र यः एकादेशः आटः आदिवद् भवति, तेन आट्तो धर्मः ऐ इत्यत्र आगच्छति। तदर्थम् अत्र एतत् सूत्रम् आवश्यकं वर्तते आद्यवद्भाव विधानाय। यथा शक्येत कर्तुम् आटश्च अचि वृद्धिर्भवति। यद्यपि आटस्य इति सूत्रं चरितार्थं भवति, क्व चरितार्थं भवति, यत्र एकादेशः नास्ति। ऐहिष्ट ऐक्षिष्ट, ऐक्षिष्ट्यत्र ईक्षदर्शन इति धातुः, तत्रापि लुङ् लकारः, तत्र ऐक्षिष्ट इति लुङ् लकारे प्रथम पुरुषैकवचने रूपं निष्पद्यते। अत्र आटि परे कश्चन एकादेशः नास्ति, अतः अत्र आटस्य इति सूत्रं चरितार्थं भवति। तत्र न किमपि प्रयोजनं। किन्तु अद्यैहिष्ट कदैहिष्ट इत्यत्र आदिवद्भाव विधानाय एतस्य सूत्रस्य आवश्यकता, तत्रापि आदिवद्भाव विधानाय तत्र सूत्रस्य आवश्यकता भवति। अग्रे तावत् अपरमपि प्रयोजनं दीयते आदिवद्भावस्य कृदन्त प्रातिपदिकत्वे च। यदा कृदन्तत्व धर्मं
धर्मः आनेयः भवति, प्रातिपदिकत्वधर्मः आनेयः भवति, तदापि आदिवद्भावस्य आवश्यकता वर्तते। कृदन्तप्रातिपदिकत्वे च प्रयोजनं कुत्र? यथा धारयः पारयः। अत्र धारयः पारयः इति कथं सिद्ध्यति? अत्र ध्रीधातुः प्रीधातुः, अत्र हेतुमति च इति णिचि सति अत्र अचोणिति इति सूत्रेण वृद्धौ सत्यां धारि पारि इति जायते। धारयति इति विग्रहे अत्र किं भवति? अत्र अनुपसर्गा लिम्प बिंद धारि पारि वेद देज चेति साति साहिभ्यश्च इति सूत्रं वर्तते। अनेन सूत्रेण अनुपसर्गात् अर्थात उपसर्ग रहितात् लिम्प धातोः, विंद धातोः, धारि धातोः, पारि धातोः, देहि धातोः एवं अत्र इदि तत्र वेदि उदि ची जी ची जी ची जी चेति साति साहि एभ्यः सर्वेभ्यः धातुभ्यः अत्र किं भवति? श प्रत्ययः भवति। अर्थात बिंद लिम्प धातुः, विंद धातुः, धारि धातुः, पारि धातुः, वेदि धातुः, उदेजि धातुः, चेति धातुः एवं एवं साति धातुः। अयं साति सौत्रः धातुः वर्तते। तथैव शः मर्षणे धातुः यस्य साह्यः इति रूपं भवति। एवं एतान् एते धातवः ये वर्तन्ते तेभ्यः सर्वेभ्यः अपि कर्तरि श प्रत्ययः भवति। तो धारयति इति पारयति इति विग्रहे अनेन अनुपसर्गा लिम्प प्रभृति लिम्पादि सूत्रेण अत्र श प्रत्ययः षकारस्य संज्ञायां जातायां लोपे च कृते धार्या पार्य इत्यत्र शपि सति धारि अ पारि अ इत्यवस्थायां शपः सार्वधातुकत्वात् तस्मिन् परे सार्वधातु सार्वधातुकार धातुकयोः इति सूत्रेण अत्र गुणे अयादेशे धारय अपारय अ इति जायते। अनयोः स्थाने अत्र अतोगुणे प्ररूपे कृते सति धारय पारय स्वादिकार्ये सति धारयः पारयः इति प्रयोगो सिद्ध्यता। अत्र यः एकादेशः सः अकृतप्रत्ययस्य शपः कृतप्रत्ययेन श इत्यनेन सह पररूप एकादेशः सम्पद्यते। यतो हि उभयत्र अकारः अवशिष्यते। तेन ह्रस्वात् अकारात् अपदान्तात् ह्रस्वात् अकारात् परस्य अत्र गुणे अकारे पर्यत्र प्ररूपे सति धारय पारय स्वादिकारे कृते सति धारयः पारयः इति रूपं निष्पद्यते। अत्र यः एकादेशः पररूपः सः अत्र कृत अकृतोः एकादेशः। अत्र कृत प्रत्ययः श इत्यस्य अकारः अन्तिमः वर्तते। ततः पूर्वं शपः अकारः यः शपः अकारः भवति शप् तावत् विकर्ण प्रत्ययः सः अत्र अकृत प्रत्ययः वर्तते। तस्य कृत संज्ञा नास्ति। एवं उभयोः अत्र किं जायते? जय श्री राम। अत्र यः एकादेशः पररूप एकादेशः भवति तदा तत्र कृदन्तमपि वर्तते प्रातिपदिकमपि वर्तते। तर्हि अत्र कथम आदिवद्भावः स्यात्? यथा अत्र
कृदन्तं यदा आनेयं तदा तत्र आदिवद्भावः करणीयः। प्रातिपदिकत्वम् आनेयं चेत् तर्हि तदर्थः प्रयत्नः करणीयः। तर्हि उच्यते केवलं कृदन्तत्वं केवलं प्रातिपदिकत्वं वा कुत्र वर्तते? तदस्ति कारकः हारकः इत्यत्र। अत्र कारकः इत्यत्र क्री धातोः ह्री धातोः ढौल् प्रत्ययः तेन कारक इति हारक इति रूपं निष्पद्यते। तत् कृदन्तत्वमपि वर्तते, कृदन्तत्वात् प्रातिपदिकत्वमपि वर्तते इत्यस्य स्वरूपं सिद्ध्यति। अग्रे तावत् एतद्विषये अत्र सूत्रं भिन्नं वर्तते। अर्थात् भवतः कार्यस्य निष्पत्तये अन्तादिवच्च इति सूत्रेण क्वचित् पूर्वान्तवद् भाव विधानाय तिष्ठस्थले एवं क्वचित् तिष्ठस्थले परादिवद् भाव विधानाय एतत् सूत्रं स्वीकृतं वर्तते। तत्सम्बन्धीनि भूयांसि उदाहरणानि अपि अत्र प्रदर्शितानि। किन्तु केवलं तत्र एवं विचारणीयमस्ति, एवं भूतमपि किमपि उदाहरणं वर्तते यत्र न तु अन्तवद्भावः भवति न च परादिवद्भावः भवति। अर्थात् उभयत्र अन्तादिवच् इति सूत्रस्य तत्र प्रवृत्तिर्नैव जायते। एवं भूतमस्त्रं किमस्ति इति प्रायः समेषां जिज्ञासूनां हृदि जिज्ञासा इयम् उदेति। तदर्थमत्र वार्तिककारः कथयति अभ्यासादीनां ह्रस्वत्वे। जय श्री राम, जय श्री राम। अर्थात अभ्यासादीनां ह्रस्वत्वे अन्तादिवद्भावः न भवति इति वक्तव्यम्। अर्थात अभ्यासादीनां यदा ह्रस्वः विधेयः भवति तदा तत्र अन्तवद्भावोऽपि न भवति, अर्थात् पूर्वान्तवद्भावोऽपि न भवति, परादिवद्भावोऽपि न भवति। तत्र प्रश्नः भवति अभ्यासादीनां ह्रस्वत्वे न इति भवता कथितम्। तर्हि एते ह्रस्वादयः के सन्ति येषां स्मरणं भवता अत्र विहितं? तद्विषये च अन्तादिवद्भावस्य प्रतिषेधोऽपि कथितः। ते अभ्यासादयः के सन्ति? उच्यते अभ्यासोहाम्बार्थ नदी नपुंसकोपसर्जन ह्रस्वत्वानि। एतानि अभ्यासादीनि अत्र दर्शितानि। अर्थात अत्र अभ्यास ह्रस्व विषय। जय श्री राम। एवमेव अत्र ऊह धातो ह्रस्वत्व विषये एवमेव अभ्यास ह्रस्व विषये ऊह विषये अम्बार्थ ह्रस्व विषये अम्बार्थ इत्युक्ते अम्बार्थ नदी नपुंसक उपसर्जन ह्रस्व एतेषां समेषां विधान विषये अत्र अन्तादिवच् इति सूत्रस्य प्रवृत्तिर्न भवति। अतएव भाष्यकारः एतस्य वार्तिकस्य नाभ्यासादीनां ह्रस्वत्व इत्यस्य व्याख्यानं कुर्वन् कथयति अभ्यासादीनां ह्रस्वत्वे न अन्तादिवत् भवति इति वक्तव्यम्।
प्रश्नः भवति एते अभ्यासादयः के सन्ति के पुनः अभ्यासादयः भगवता भाष्यकारेण उक्तम् अभ्यासोदाहम्बार्थ नदी नपुंसकोपसर्जन ह्रस्वत्वानि इत्युक्तम् अर्थात अभ्यास ह्रस्व विषये ऊह ह्रस्व विषये अम्बार्थ ह्रस्व विषये नदी ह्रस्व विषये नपुंसक ह्रस्व विषये उपसर्जन ह्रस्व विषये अत्र न तु अन्तवद्भावः भवति न तु पूर्वान्तवद्भावः भवति इत्युक्तम् एतेषाम् अभ्यासादीनाम् उदाहरणानि अपि अत्र दत्तानि यथा अभ्यासस्य उदाहरणं वर्तते अभ्यासादीनां ह्रस्वत्वे नन्तादिवत् भवति इति वक्तव्यम् के पुनः अभ्यासादयः अभ्यासोहाम्बार्थ नदी नपुंसकोपसर्जन ह्रस्वत्वानि यथा नपुंसक अभ्यास ह्रस्वस्य विषये अत्र इयाज उवाप इति अत्र यज धातु एवं वप धातु यज देव पूजा संगतिकरण यज्ञदानेषु इति यज धातु वप डुवप बीज संतापने बीज वपनाधिकारी अत्र यज धातोः अथ वप धातोः अत्र लिट् लकारः प्रथम पुरुषस्य एकवचनं ति इति अस्य परस्मैपदत्वात् लिङ्गः तत्र किं भवति अत्र यज ति इति वर्तते वप ति इति वर्तते उभयत्र अत्र परस्मैपदानां ळलथुसुषलमाः इति सूत्रेण टिपः स्थाने ळलि इति आदेशे यज आ वप आ अतः लिट् धातुरनभ्यासस्य इति सूत्रेण कृदित्वे अभ्यासादिकार्ये प्रत्यय यज आ वप आ इत्यवस्था वर्तते अत्र वचिष्वपि यजादीनां किति चेत् सूत्रेण अत्र सम्प्रसारणस्य अत्र अभ्यासस्य सम्प्रसारणे यकारस्य इकारे वकारस्य उकारे अन्यत् कार्ये कृते सति इयाज इति रूपम् उवाप इति रूपं जायते अत्र इयाज उवाप इत्यत्र यदा उप इति उपसर्गस्य स्वरूपं जायते तदा आद्गुणः इति गुणे कृते सति अत्र उपेयाज उवोवाप इति स्वरूपं भवति अत्र प्रश्नः जायते यत्र यदा उप इयाज उप उवाप इत्यत्र गुणः कार्यं भवति जय श्री राम अनन्तरम् अत्र यदा तत्र उपसर्गत्वं तत्र धातुत्वम् आनेयं भवति तदा परादिवद्भावेन तत्र धातुत्वम् आरोप्यते एवं स्वरूपं तत्र जायते अभ्यासादीनां ह्रस्वत्वे नान्तादिवच्च इति उक्तम् ये पुनः अभ्यासादयः इति विषये चिन्तितमस्ति तत्र अभ्यासस्य उपेयाज उवोपाप तत्र किं स्यात् उपेयाज इत्यत्र यः ए वर्तते उपो वाप इत्यत्र यः ओ वर्तते तस्य अत्र ह्रस्वः स्यात् ह्रस्वः इति सूत्रेण अभ्यासस्य ह्रस्वः भवति अभ्यास ह्रस्वत्वम् एवं ऊहेर् ह्रस्वत्वम् उप उह्यते प्र उह्यते परा उह्यते इति विग्रहे
अत्रापि ऊह इत्यस्य ह्रस्वस्य प्रसक्तिः भवति, किन्तु अनेन यदा तत्र परादिवद्भावः क्रियते तदा तन्न जायते एवं रूपेण तत्र चिन्तितम्। अग्रे तावत् उदाहरणं भवति। ऊहस्य उदाहरणं जातम्, इयज् इति विषयेपि उदाहरणम् अत्र चिन्तितम्। अधुना उच्यते अम्बार्थ नदी नपुंसक उपसर्जन ह्रस्वत्वानि। अम्बार्थ यः ह्रस्वः, अम्बार्थ नद्योः ह्रस्वः इति सूत्रेण यत्र ह्रस्वः भवति, नदी इत्यत्रापि तेनैव ह्रस्वः, अम्बार्थ नद्योः ह्रस्वः जायते। नपुंसक इत्यत्र ह्रस्व नपुंसके प्रातिपदिकस्य इति सूत्रेण ह्रस्वः भवति। उपसर्जनस्य ह्रस्वत्वं गोस्त्रीयोरुपसर्जनस्य सूत्रेण तत्र ह्रस्वकार्यं भवति। तत् सर्वत्र ह्रस्वे सति यदा अन्यस्य वर्णस्य तेन सह संयोगः क्रियते तत्र एकादेशः क्रियते, दीर्घरूपा एकादेशः, यथा अम्बात्र अक्कात्र कुमारीदं किशोरीदं आराशस्त्रीदं धानाशस्कुलीदं, एतानि उदाहरणानि अत्र सन्ति। उपोह्यते अत्र ऊह वितर्के इति धातुः उपिति उपसर्गः, अत्र ह्रस्वे सति उप इति उपसर्गेण सह आदिगुणै सूत्रेण गुणाधिकारे सति यदा उपोह्यते इति तस्य स्वरूपं जातं तदा अत्र पुनः ऊह ह्रस्वस्य प्राप्तिः अत्र कथिता भवति। कथम् अत्र ह्रस्वत्वं स्यात्? उपोह्यते, प्रोह्यते, परोह्यते, अत्र ओकारस्य ह्रस्वे अत्र उकारः स्यात्। उपोह्यते इत्यत्र एवं तस्य भिन्नमेव स्वरूपं स्यात्। ऊहरह्रस्वत्वम् उपोह्यते, प्रोह्यते, परोह्यते, अत्रापि यः एकादेशः तत्र कार्यविधानाय अत्रापि परादिवद्भावः भवति। एवं अत्र उपसर्जन ह्रस्वत्व विषये, जैसे अम्बात्र अक्कात्र कुमारीदं किशोरीदं आराशस्त्रीदं धानाशस्कुलीदं निष्कौशाम्बिः निष्कौशाम्बीदं निर्वाराणसीदं, अत्र अभ्यासस्य उदाहरणं वर्तते उपेयाज उपेवाप ऊहेर् ह्रस्वस्य यत् स्वरूपं तत्र उच्यते उपोह्यते, प्रोह्यते, परोह्यते। अम्बार्थ विषये अम्बार्थ नदी ह्रस्व अम्बार्थ नदी नपुंसक उपसर्जन ह्रस्वत्वानि अत्र गृह्यन्ते। यथा हे अम्ब, हे अक्क, हे अल् इति अम्बार्थक शब्दानां तत्र संबोधने रूपम्। तो अम्ब अत्र अक्क अल् इत्यत्र सवर्ण दीर्घे कृते सति अत्र अम्बार्थत्वानयनाय तत्र परादिवत् भावः क्रियते। जय श्री राम। एवं एतस्य उदाहरणम् अत्र अम्बार्थ ह्रस्व विषये भवति। एवं नदी ह्रस्व विषये अम्बार्थ नद्योः ह्रस्व इति सूत्रेण अत्र भवति। तत्र स्वरूपं किमस्ति? कुमारीदं किशोरीदम् इति तस्य उदाहरणं वर्तते। तो एवं अग्रे तत्र उदाहरणं वर्तते आराशस्त्रीदं धानाशस्कुलीदम्। अत्र किमस्ति? अत्रापि उपसर्जन ह्रस्वं नहीं, क्षम्यताम्,
कुमारीदम किशोरीदम इत्यत्र तु नदी संज्ञकम ह्रस्वत्वम् आराशस्त्री इदम धानाशस्कुली इदम अत्र नपुंसकस्य तत्र अत्र ह्रस्वत्वं वर्तते रसोनुपुंसके प्रातिपदिके सूत्रेण ह्रस्वत्वम्। तो एवं एतद् विषय अत्र चिन्तितमस्ति। अग्रे तावत् अस्ति निष्कौशाम्बी। कौशाम्ब्याः निष्क्रान्ता इति निष्कौशाम्बी अत्र उत्सर्जनः भवति गोस्त्रोत्सर्जनस्य सूत्रेण अत्र ह्रस्वं भवति। एवं निष्कौशाम्बीदं निर्वारणसीदं। तो एवं अभ्यासह्रस्वस्य विषये ऊहाह्रस्वस्य विषये अम्बार्थ शब्दानां नदीवाचकानां शब्दानां नपुंसकस्य च ह्रस्वत्वग्रहणे विषये अत्र कार्यं करणीयं। तेन उत्सर्जनग्रहणात् अत्र ह्रस्वत्वं प्राप्नोति इति अत्र चिन्तितम्। अत्र कैयटाः अपि किञ्चित् भक्ति यथा उपेयाय इत्यत्र उ प्लस् इजाय इति स्थिते अत्र आद्गुणः इति गुणस्य प्राप्तिः प्रोह्यते इत्यत्र अणग्रहणानुवृत्तिं उभयताश्रयणेनान्तादिवच इति अत्र किं करणीयम्। तो एवं एतद्विषये अग्रे बहुत उच्यते। अभ्यासोहाम्बार्थ नदी नपुंसकोपसर्जन ग्रहणेन ग्रहणाद् ह्रस्वत्वं प्राप्नोति इति अत्र चिन्तितम्। अम्ब इत्यत्र यथा पूर्वमुक्तं वार्थनतिर्हस्यति ह्रस्वस्य विषये चिन्तनं निष्कौशाम्बी इति नपुंसक ह्रस्वस्य विषये चिन्तनमस्ति इत्थम् उच्यते। भाष्यकारः कथयति एतत् प्रयोजनं यत् भवता दत्तं यत् अभ्यासादीनाम् अन्तादिविद्भावः न भवेत् एतदर्थम् अभ्यासादीनां ह्रस्वत्वे अन्तादिविद्भावः न भवति इति कथितम्। उच्यते न वा बहिरङ्गलक्षणत्वात् एतद् न वक्तव्यम्। किं कारणं? बहिरङ्गलक्षणत्वात् अन्तरङ्गं ह्रस्वत्वं बहिरङ्गाश्च एते विधयः। अतरङ्गकार्यं किमस्ति? ह्रस्वविधानं कार्यम्। शेष विषय अत्र उच्यते यत् वर्णाश्रय विधौ च अन्तादिभावः न प्राप्नोति। किं प्रयोजनं? प्रयोजनं खट्वाभिर्जुहाव अस्या अश्व खट्वाभिमालाभि अतोभिः ऐष इति ऐष न भवति। कथं न भवति? तपरकरण सामर्थ्यात् न भविष्यति। तपरकरण सामर्थ्यात् खट्वाभिमालाभिः इत्यत्र अतोभिः ऐष इत्यस्य प्रवृत्तिर्न स्यात्। खट्वा इत्यत्र दीर्घाकारः, माला इत्यत्र दीर्घाकारः। एवं किमपि वचनं तादृशं स्यात्। अथवा अत्र विधानं भवतु नाम अतो विषयस् इत्यस्य ऐस् प्राप्नोति। उच्यते नैष दोषः तपरकरण सामर्थ्यात् न भविष्यति। अतो हि अत्र तपरकरणं वर्तते अतो विषयस् अतः इति। अत्र माला इति शब्दः आकारान्तः शब्दः वर्तते। खट्वा इति शब्दः आकारान्तः शब्दः वर्तते। तो अत्र अतोभिः ऐस् इति ऐस् विधानाय अत्र अन्ताद्विद्भावः भवति। उच्यते नैष दोषः तपरकरण सामर्थ्यात् न भविष्यति। तपरकरण सामर्थ्यात् न भविष्यति। अस्ति अन्यत् तपरकरणे प्रयोजनं किं? कीलालपाभिः शुभं याभिः। अत्र खट्वाभिः जुहाव अस्याः अश्व इत्यादि विषये यत् दूषणमत्र दत्तं वर्तते तस्य वारणम् आत् इति तपनिर्देशेन न भवितुमर्हति। कथम्? अस्त्यन्यत् तपरकरणे प्रयोजनं। तत्र तपरकरणस्य अन्यत् प्रयोजनं वर्तते। किं वर्तते? तत्र कीलालपाभिः शुभं याभिः। अत्र कीलाल इति शब्दः। कीलालं पीबति इति कीलालपः। शुभं याति इति शुभं या। अत्र किप् प्रत्ययः तस्रवापः लोपः। कीलालपा शुभं या इति प्रयोगो भवतः।
एवं अत्र प्रयोजनमत्र दत्तं प्रकरणे प्रयोजनं कीलालपाभिः शुभं याभिः तत्र यथा जुहाव इति एकं प्रयोजनमत्र दत्तम् आतौ लडः इत्यौतं प्राप्नोति अस्याः अश्वः इति एकः पदान्तस्य पूर्वरूपत्वं प्राप्नोति तो एवं अत्र उच्यते जुहाव इत्यत्र परादिभावेन आत्ममादाय किं तत्र जुहाव इत्यत्र अन्तवद्भावे अत्र आत्ममादाय अत्र कार्यं भवति एवं अस्याः अश्वः अत्र एकः पदान्तते यत्र पूर्वरूपत्वं प्राप्नोति अश्व इत्यत्र तदा एतस्य करणाय अत्र एतस्य सूत्रस्य प्रयोजनं वर्तते अत्र एकं निषेधं वार्तिकम् अस्ति किमस्ति न वा ताद्रूप्यातिदेशात् न वा एतद् वक्तुं किं कारणम् अताद्रूप्यातिदेशात् ताद्रूप्यस्य अतिदेशः भवति न हि ताद्रूप्यम् अतिदिश्यते ताद्रूप्यम् एतस्य अतिदेशः न भवति अत्रोच्यते भगवता भाष्यकारेण न वा वक्तव्यं किं कारणम् अताद्रूप्यातिदेशात् न हि ताद्रूप्यम् अतिदिश्यते रूपाश्रया वा एते विधयः अताद्रूप्यात् न भविष्यति अर्थात यत्र शब्दस्य आनपूर्वी गृह्यते तस्यैव ग्रहणं स्यात् धर्मस्य अतिदेशेन कार्यं न भवितुमर्हति इति तात्पर्यं वर्तते अत्र कैयटः अपि सम्यक् व्याख्याति स कथयति कार्यमात्रम् अनेन अतिदिश्यते न तु तस्य रूपम् अतिदिश्यते अतः कार्यं तु भवतु नाम किन्तु तस्य स्वरूपस्य अतिदेशः न भवति विशिष्टवर्णरूपाश्रयाश्चैते विधयः नातिदिश्यन्ते तो विशिष्टवर्णरूपाश्रयाः ये विधयाः सन्ति ते विधयाः अत्र न भवन्ति इत्यर्थः तुकि असिद्धवचनं च अस्यार्थस्य लिङ्गं तुकि असिद्धवचनम् एतस्य अर्थस्य अत्र लिङ्गम् अर्थात् हेतुः वर्तते यदि हि वर्णाश्रयो विधिः अनेन अतिदिश्यते वर्णाश्रयः विधिः यः विधि वर्तते सत्यस्य अतिदेशः भवितुमर्हेत् तदा अधीत्य प्रेत इत्यादीनाम् तत्र एकादेशस्य अत्र ह्रस्वं प्रति आदिवद्भावः अत्र युक्तिसङ्गतः भवितुमर्हति इत्थम् एतस्य सूत्रस्य विषये अत्र विचारः अत्र जायते अत्रैव प्रदीपकारः कथयति तुकि असिद्धवचनं च अस्य अर्थस्य लिङ्गम् अस्य अर्थस्य अर्थात् एतस्य प्रयोजनस्य लिङ्गं किं वर्तते तुकि असिद्धवचनं तुकः असिद्धविधानं यदि हि वर्णाश्रयः विधिः अनेन अतिदिश्येत तदा अधीत्य प्रेत इत्यादौ एकादेशस्य ह्रस्वत्वं प्रत्यादिवद्भावात् तुकः सिद्धत्वात् तुकि असिद्धत्वं न स्यात् एवं रूपेण अत्र चिन्तितवान् कैयटोपि इत्थम् एतस्य सूत्रस्य व्याख्यानं सम्पद्यते अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।